नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। एका जातिः एको धर्मः एको देवः मनुष्यस्य इति गुरुदेवदर्शनं कालादिवर्ति लोकेभ्यः भारतस्य योगदानं कृतं महापुरुषः भवति श्रीनारायण गुरुदेवः इति राष्ट्रपति श्री द्रौपदी मुर्मु अभिप्रैति स्म। गुरुदेवस्य महासमाधिशताब्देः दिवर्षपर्यन्तं यावत् सम्पद्यमाने आघोषपद्धत्याः उद्घाटनं सा निरवहत्। भाविपरम्परायां मनुष्यत्वे विश्वसितुं पठितानि गुरुतत्त्वानि लोकस्य पुरतः विद्यमानसङ्घर्षाणां परिहारः भवति। एकोनविंशतिशताब्द्यां नवोत्थाने नीयमानेषु अग्रगण्येषु प्रधानी आसीत् श्रीनारायणगुरुदेवः इति च सा प्रास्तौत्। आत्मशुद्धेः लालित्यस्य सार्वत्रिकस्नेहस्य च प्राधान्यं सः महात्मा मानवान् पाठयति स्म। अनेन महात्मेन स्थापिताः देवालयाः विद्यालयाः साहित्यस्थापनानि च परम्परेषु सामूहिक औन्नत्यं ददुः। बङ्गलादेशराज्ये आगामिनि वर्षे एप्रिल् मासे राष्ट्रीयनिर्वाचनं सम्भवेत् इति तत्कालनियुक्तनेता मुहम्मद् यूनुस् महोदयः प्रस्तौत्। भूतपूर्वप्रधानमन्त्रिणः शेख् हसीना महोदयायाः निष्कासनस्य पश्चात् समागतराष्ट्रीयप्रतिसन्धिपश्चात्तले एव निर्वाचनप्रख्यापनं सः अकरोत्। धन्यवादः।